अथ पञ्चमः सर्गः। ततः समध्यम् गतमंशुमन्तम् ज्योत्स्नावितानम् मुहुरुद्वमन्तम् ददर्श धीमान् भुवि भानुमन्तम् गोष्ठे वृषम् मत्तमिव भ्रमन्तम् लोकस्य पापानि विनाशयन्तम् महोदधिम् चापि समेधयन्तम् भूतानि सर्वाणि विराजयन्तम् ददर्श शीतांशुमथाभियान्तम् या भाति लक्ष्मीर्भुवि मन्दरस्था यथा प्रदोषेषु च सागरस्था तथैव तोयेषु च पुष्करस्था रराजसा चारुनिशाकरस्था हंसो यथा राजतपञ्जरस्थः सिंहो यथा मन्दरकन्दरस्थः वीरो यथा गर्वितकुञ्जरस्थश्चन्द्रोऽपि बभ्राज तथाम्बरस्थः स्थितः ककुद्मानिव तीक्ष्णशृङ्गो महाचलश्वेत इवोर्ध्वशृङ्गः हस्तीव जाम्बूनदबद्धशृङ्गो विभाति चन्द्रः परिपूर्णशृङ्गः विनष्टशीताम्बुतुषारपङ्को महाग्रहग्राह विनष्टपङ्कः प्रकाशलक्ष्म्याश्रय निर्मलाङ्को रराजचन्द्रो भगवान् शशाङ्कः शिलातलम् प्राप्य यथा मृगेन्द्रो महारणम् प्राप्य यथा गजेन्द्रः राज्यम् समासाद्य यथा नरेन्द्रस्तथा प्रकाशो विरराजचन्द्रः प्रकाशचन्द्रोदयनष्टदोषः प्रवृद्धरक्षः पिशिताशदोषः रामाभिरामेरितचित्तदोषः स्वर्गप्रकाशो भगवान् प्रदोषः तन्त्रीश्वराः कर्णसुखाः प्रवृत्ताः स्वपन्ति नार्यः पतिभिः सुवृत्ताः नक्तञ्चराश्चापि तथा प्रवृत्ता विहर्तुमत्यद्भुतरौद्रवृत्ताः मत्तप्रमत्तानि समाकुलानि रथाश्वभद्रासनसङ्कुलानि वीरश्रिया चापि समाकुलानि ददर्श धीमान् स कपिः कुलानि परस्परम् चाधिकमाक्षिपन्ति भुजांश्च पीनानधिविक्षिपन्ति मत्तप्रलापानधिविक्षिपन्ति मत्तानि चान्योन्यमधिक्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति ददर्श कान्ताश्च समालभन्त्यस्तथा परास्तत्र पुनः स्वपन्त्यः सुरूपवक्त्राश्च तथा हसन्त्यः क्रुद्धाः पराश्चापि विनिश्वसन्त्यः महागजैश्चापि तथा नदद्भिः सुपूजितैश्चापि तथा सुसद्भिः राजवीरैश्च विनिश्वसद्भिः ह्रदा भुजङ्गैरिव निश्वसद्भिः बुद्धिप्रधानान् रुचिराभिधानान् संश्रद्दधानान् जगतः प्रधानान् नानाविधानान् रुचिराभिधानान् ददर्श तस्याम् पुरि यातु धानान् ननन्द दृष्ट्वा स च तान् स्वरूपान् नानागुणानात्मगुणानुरूपान् विद्योतमानान् स च तान् स्वरूपान् ददर्श कांश्चिच्च पुनर्विरूपान् ततो वरार्हाः सुविशुद्धभावास्तेषाम् स्त्रियस्तत्र महानुभावाः प्रियेषु पानेषु च सक्तभावा ददर्श तारा इव सुस्वभावाः स्त्रियोज्ज्वलन्तीस्त्रपयोपगूढा निशीथकाले रमणोपगूढाः ददर्श काश्चित्प्रमदोपगूढा यथा विहङ्गा विहगोपगूढाः अन्याः पुनर्हर्म्यतलोपविष्टास्तत्र प्रियाङ्केषु सुखोपविष्टाः भर्तुः पराधर्मपरा निविष्टा ददर्श धीमान् मदनोपविष्टाः अप्रावृताः काञ्चन राजिवर्णाः काश्चित्परार्ध्यास्तपनीयवर्णाः पुनश्च काश्चिच्छशलक्ष्मवर्णाः कान्तप्रहीणा रुचिराङ्गवर्णाः ततः प्रियान् प्राप्य मनोभिरामान् सुप्रीतियुक्ताः सुमनोभिरामाः गृहेषु हृष्टाः परमाभिरामा हरिप्रवीरः स ददर्श रामाः चन्द्रप्रकाशाश्च हि वक्त्रमाला वक्राः सुपक्ष्माश्च सुनेत्रमालाः
विभूषणानाम् च ददर्शमालाः शतह्रदानामिव चारुमालाः न त्वेव सीताम् परमाभिजाताम् पथि स्थिते राजकुले प्रजाताम् लताम् प्रफुल्लामिव साधुजाताम् ददर्श तन्वीम् मनसाभिजाताम् सनातने वर्त्मनि सन्निविष्टाम् रामे क्षणीम् ताम् मदनाभिविष्टाम् भर्तुर्मनः श्रीमदनुप्रविष्टाम् स्त्रीभ्यः पराभ्यश्च सदा विशिष्टाम् उष्णार्दिताम् सानुसृतास्रकण्ठीम् पुरावरारोहोत्तमनिष्ककण्ठीम् सुजातपक्ष्मामभिरक्तकण्ठीम् वने प्रनृत्तामिव नीलकण्ठीम् अव्यक्तरेखामिव चन्द्रलेखाम् पाम् सुप्रदिग्धामिव हेमरेखाम् क्षतप्ररूढामिव वर्णरेखाम् वायुप्रभुग्नामिव मेघरेखाम् सीतामपश्यन्मनुजेश्वरस्य रामस्य पत्नीम् वदताम् वरस्य बभूव दुःखोपहतश्चिरस्य प्लवङ्गमो मन्द इवाचिरस्य इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 5मः सर्गः।